नमस्कार मित्राणि, शुभसन्ध्या। बहूनां तत्र निवेदनम् आसीत् यत् भवन्तः यां कक्षामेव स्वीकुर्वन्ति गूगल् मीट् द्वारा, तामेव कक्षां यूट्यूब् मध्ये प्रसारयन्तु। अतः सर्वेषाम् अनुरोधं स्वीकृत्य नाम दिनत्रयम् अभवत् वयमेव यूट्यूब् द्वारा अपि कक्षां चालयामः। अद्य चतुर्थदिवसे पुनः केचन परीक्षोपयोगिप्रश्नान् अत्र चर्चां कुर्मः। ये खलु गूगल् मीट् मध्ये कक्षाया मध्ये पठितुं न शक्नुवन्ति, ते अत्र एव नाम पठितुम् अर्हन्ति। स्वस्य समस्याविषये अपि अत्र वक्तुं पारयन्ति। सन्देहनिवारणम् अपि अत्र कर्तुमपि अर्हन्ति एव। सम्प्रति वयं केचन नूतनप्रश्नानां विषये एव चर्चां कुर्मः एव। इतः पूर्वं दिनत्रयं वयम् इतोपि प्रतिदिनं परीक्षोपयोगि 30 प्रश्नान् एव आलोचयामः। यदि तद् न दृष्टवन्तः तर्हि उपरि ऐ बटन् मध्ये तस्य लिङ्क् अस्ति, गत्वा तद् द्रष्टुम् अर्हन्ति एव। कक्षायाः सूचनादिकं निमित्तं भवन्तः अत्र प्रवेष्टुम् अर्हन्ति। टेलिग्राम् मध्ये निश्चयेन प्रविशन्तु, तथा भवन्तः PDF आदिकं प्राप्स्यन्ति एव। अस्तु, सम्प्रति अद्यतन या कक्षा अस्ति अत्र केवलं वयं शिक्षणपद्धतिसम्पर्के एव अधिकाधिक आलोचनां कुर्मः। अत्र शिक्षा आयोगः नास्ति, शिक्षणकौशलं शिक्षणपद्धति एतयोः विषये एव वयं साम्प्रतिकसमये चर्चयामः एव। परवर्ती प्रथमं प्रश्नं पश्यन्तु। पठनकौशलस्य विधिः वर्तते। प्रथमप्रश्नः अस्ति, पठनकौशलस्य विधिः वर्तते। अस्माकं 4 भाषाकौशलानि सन्ति, तत्र तृतीयं भाषाकौशलं भवति एव पठनकौशलं। श्रवणं, भाषणं, पठनं, लेखनम् एतानि 4 एव अस्माकं भाषाकौशलानि सन्ति। एतेषु तृतीयं किमस्ति? पठनकौशलम्। अत्र प्रश्नं करोति, पठनकौशलस्य विधिः वर्तते, एतेषु का विधिः? पठनकौशलस्य एकः अंशः अस्ति इति। अक्षरविधिः, शैक्षिकभ्रमणविधिः, कथनविधिः, अभिनयव्यक्तिविधिः इति। एवं प्रकारेण 4 विकल्पाः सन्ति एव। पठनकौशलस्य छात्राणां विकासार्थम् एकः नियमः अस्ति। नियमः इत्युक्ते तत्र क्रमः अस्ति। तेन क्रमेण यदि वयं पठनकौशलस्य विकासं कुर्मः, तेन छात्राणां नाम किं विकासनिश्चयेन भवति एव। अतः पठनकौशलस्य विधिः इत्युक्ते किं? प्रारम्भिकसमये वर्णविधिः इत्युक्ते छात्राणां कृते प्रारम्भिकसमये वर्णं पाठयन्ति। वयमपि पठितवन्तः। प्रारम्भिकसमये अ आ इति वर्णं वयं पठितवन्तः। अ पुनश्च आ एतद् वर्णं वयं प्रारम्भिकसमये पठितवन्तः। तदुपरान्तं शब्दविधिः, यथा क इति वर्णं व्यवहारं कृत्वा एकं शब्दं पठितवन्तः, कटकम् इति। अथवा ग इति वर्णं व्यवहारं कृत्वा ग्रीवा। एवं प्रकारेण एकमेकं शब्दं पठितवन्तः। तृतीयम् आसीत् वाक्यम्। अतः पठनकौशलस्य विकासाय अत्र विधित्रयमस्ति। एकं भवति वर्णविधिः, द्वितीयं भवति शब्दविधिः, तृतीयं भवति वाक्यविधिः। तृतीयं भवति वाक्यविधिः। प्रारम्भिकसमये वर्णविधिः अथवा अक्षरविधिः, द्वितीयं भवति शब्दविधिः, तृतीयं भवति एव वाक्यविधिः। प्रारम्भिकसमये अक्षरज्ञानं, द्वितीये शब्दज्ञानं, तृतीये वाक्यस्य ज्ञानं भवति। अतः अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति? पठनकौशलस्य विकासाय वयम् अक्षरविधेः एव पालनं कुर्मः एव। पठनकौशलस्य विकासाय तु वयं छात्रान् नीत्वा भ्रमणाय गन्तुं न पारयामः। भ्रमणाय नयामः चेत् तत्र स्मरणशक्तिः नास्ति, चिन्तनशक्तेः विकासः भवितुम् अर्हति, न तु अस्माकं पठनकौशलस्य। अतः अयं विकल्पः न भविष्यति एव। कथनविधिद्वारा भाषणकौशलस्य विकासः भवति, न तु पठनकौशलस्य। अभिव्यक्तिविधिद्वारा अपि केवलं स्वस्य चिन्तनकौशलस्य अथवा भाषणकौशलस्य विकासः भवति, न तु पठनकौशलस्य। अग्रे पश्यामः परवर्ती प्रश्नं। प्रस्तावना, विषय उपस्थापनं, तुलना, सामान्यीकरणं, प्रयोगः च एषा पञ्चपदी केन प्रस्तुता? इत्युक्ते अत्र प्रश्नं करोति, प्रारम्भिकसमये प्रस्तावना भवति। ये खलु साम्प्रति एव शिक्षाशास्त्रे समाप्तं कृतवन्तः। चिन्तयामि ते एतस्मिन् विषये सम्यक् रूपेण तेषां धारणा अस्ति इति, अथवा पूर्वमपि येषां समाप्तं जातं तेषाम् एतस्मिन् विषये धारणा अस्ति इति। प्रस्तावना, विषय उपस्थापनं, तुलना, सामान्यीकरणं, प्रयोगश्च एषा पञ्चपदी केन प्रस्तुता? पञ्चपदी इत्यस्य प्रस्तुतकर्ता अथवा प्रदानकर्ता कः अस्ति इति। BP वोकेल् महोदयः, हर्बट्टीय महोदयेन, वाल्टारेणेन, अथवा न केनापि। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। प्रस्तावना, उपस्थापना, तुलना, सामान्यीकरणं, प्रयोगः अथवा मूल्याङ्कनम्। एतस्य यः प्रधानकारी अस्ति अथवा पञ्चपदी इत्यस्य यः प्रस्तुतकर्ता भवति, सः भवति हर्बट्टीय इति।
वयमपि पठितवन्तः हर्वटीय पञ्चपद्धति। यदा कदापि कक्षा भवति अथवा यदा कदापि वयं कक्षां प्रति गच्छामः अस्माकं यद् लेसन् प्लान् भवति इत्युक्ते पाठ्ययोजना भवति सा पाठ्ययोजना अपि हर्वटीय पञ्चपद्धति आधारिता एव भवति। हर्वटीय पञ्चपद्धति यदि आधारिता नास्ति चेत् सा भवितुमेव न अर्हति। अतः एतादृशं हर्वटीय एवं हर्वटीय महोदयेन एव पञ्चपद्धति इति पाठ्ययोजनायाः आरम्भः करोति एव। बी.पी. वकील् महोदय कस्य करोति? बी.पी. वकील् महोदय भवति प्रत्यक्षपद्धति, एतत् किञ्चित् स्मरणे स्थापयन्तु। वकील् महोदय भवति प्रत्यक्षपद्धति इत्यस्य एव प्रारम्भकर्ता अथवा प्रस्तुतकर्ता। प्रत्यक्षपद्धति यदा यां कामपि भाषां वयं पाठयामः, यदि तया भाषया पाठयामः नाम सा एव भवति प्रत्यक्षपद्धतिः। अत्र समीचीनम् उत्तरम् अस्ति एव हर्वटीय महोदय एव पञ्चपद्धति इत्यस्य एव प्रस्तुतकर्ता। परवर्ती प्रश्नः अस्ति यस्मिन् काव्यविधे शिक्षकः पूर्वं शब्दानां व्याख्यां करोति ततः परं श्लोकस्य अर्थं कथयति सा विधिः कया नाम्ना कथिता। अहं पूर्वमेव उक्तवान् अत्र अधिकाधिकं वयं पद्धतीनां सम्पर्के चर्चां कुर्मः। अत्र प्रश्नः अस्ति पद्धतिसम्पर्कात् इत्युक्ते अन्वयपद्धतिसम्पर्कात् यस्मिन् काव्यविधे शिक्षकः किं करोति पूर्वं शब्दानां व्याख्यां करोति ततः परं श्लोकस्य अर्थं कथयति सा विधि कया नाम्ना प्रसिद्धा इति प्रश्नमस्ति एव। पश्यन्तु काव्यविधिः अस्ति इत्युक्ते काव्यपाठनार्थं का विधिः अथवा का पद्धतिः प्रचलति? अन्वयपद्धतिः। यदि भवन्तः काव्यं पाठयन्ति तदर्थं का पद्धतिः आवश्यकी अस्ति? अन्वयपद्धतिः एव आवश्यकी भवति। अन्वयपद्धतिद्वारा एव अस्माकं काव्यशिक्षणम् अथवा पद्यशिक्षणं चलति। अन्वयपद्धतिः अपि किं भवति? द्विधा भवति। द्विधा भवति। एकमस्ति दण्डान्वयः, स्मरणे स्थापयन्तु। एकमस्ति दण्डान्वयः, अन्यमेकं भवति खण्डान्वयः। खण्डान्वयः दण्डान्वयः एवं प्रकारेण अन्वयपद्धतिः अपि द्विधा भवति एव। अतः अत्रापि विकल्पान् भवान् द्रष्टुमर्हन्ति। अतः अन्यविकल्पद्वयं व्याख्याविधिः अथवा गीतविधिः भवितुं न अर्हति। यदा वयं पद्यं पाठयामः तस्मिन् समये कस्यां पद्धत्यां प्रारम्भिकसमये शिक्षकः शब्दस्य अर्थं वदति ततः परं श्लोकस्य अर्थं कथयति एव, अथवा सा विधिः कया नाम्ना प्रसिद्धा कथिता। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति दण्डान्वयविधिः। दण्डान्वयविधिमध्ये किं भवति? श्लोकस्य सम्पूर्णम् अर्थं तत्र वदति एव। यथा दण्डः अस्ति, दण्डः सरलरूपेण भवति एव, तस्य तद् कदाचित् वक्रं न भवति अथवा अधः अपि न आगच्छति, एकस्मिन् रेखायां भवति एव। तद्वदेव दण्डान्वयपद्धत्यां सम्पूर्णविषयः सम्पूर्णश्लोकस्य अर्थः एकस्मिन् पङ्क्तिमध्ये भवति एव। किन्तु खण्डान्वयमध्ये किं भवति? प्रश्नोत्तररूपेण भवति। यथा एकं सुभाषितम् अहं श्रावयामि, विद्या ददाति विनयं विनयात् याति पात्रतां पात्रतात् धनम् आप्नोति धनात् धर्मः ततः सुखम्। एतस्य अर्थं वक्तव्यमस्ति इति छात्राणां कृते तस्मिन् स्थाने दण्डान्वयपद्धतिः किं करोति? विद्या विनयं ददाति एवं प्रकारेण सम्पूर्णं श्लोकस्य अर्थं वदति एव। किन्तु खण्डान्वयपद्धतिमध्ये किं भवति? का विनयं ददाति इत्युक्ते विद्या, विनयात् किं प्राप्तं भवति, एवं प्रकारेण प्रश्नोत्तरमाध्यमेन चलति। यदि प्रश्नोत्तररूपेण आगच्छति चेत् तत् सा विधिः भवति खण्डान्वयविधिः इति। यदि साक्षात् रेखामध्ये भवति, एकस्मिन् पङ्क्तिमध्ये भवति, पङ्क्तिः तु नास्ति वाक्यमध्ये भवति चेत् सा विधिः अस्ति अथवा सा पद्धतिः अस्ति दण्डान्वयपद्धतिः एव। परवर्ती प्रश्नं प्रति गच्छामः एव। चतुर्थप्रश्नः अस्ति आचार्य भरतानुसारं नाटकमञ्चनस्य शिक्षणस्य च प्रमुख उद्देश्यम् अस्ति। आचार्य भरतं जानन्ति, भरतस्य मतानुसारं नाटकमञ्चनस्य शिक्षणस्य च प्रमुख उद्देश्यम् अस्ति। यदा अस्माकं नाटकप्रस्तुतिः अस्ति, नाटकप्रस्तुति इत्यस्य किं मुख्यं लक्ष्यम् अस्ति? भरतं तु सर्वे वयं जानीमः एव, भरतस्य प्रसिद्धमस्ति नाट्यशास्त्रं। नाट्यशास्त्रस्य रचनाकारः भवति भरतमुनिः एव। भरतमुनि मतानुसारं शिक्षाक्षेत्रे नाटकमञ्चनस्य प्रमुखम् उद्देश्यं किं? विनोदजननं, हितोपदेशजननं, विश्रान्तिजननम् एतानि सर्वाणि। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति एतानि सर्वाणि इति। नाटकं किमर्थं भवति इत्युक्ते तत्र विनोदजननम् इत्युक्ते आनन्दप्रदानार्थम्, आनन्दप्राप्तिनिमित्तम् अपि विनोदम् इत्युक्ते आनन्दं नोदयति एव, अस्माकं मनं यः नोदयति तदेव भवति विनोद, आनन्दप्राप्तिनिमित्तम् एव नाटकं वयं पश्यामः एव।
नाम अस्माकं ग्रामेषु नगरेषु अपि नाटकस्य मञ्चस्थं भवति, तत्रापि गत्वा वयं पश्यामः। तस्य कारणं किम् अस्ति? अस्माकं विनोदजननं निमित्तमेव, आनन्दप्राप्तिनिमित्तं, हितोपदेशनिमित्तम्। इदानीन्तन नाटकेषु तथा हितोपदेशः तु नास्ति, किन्तु प्राचीनकालस्य नाटकेषु भवन्तः द्रष्टुं पारयन्ति, तत्र हितोपदेशः अपि आसीत् एव। विश्रान्तिजननम् इत्युक्ते शान्तिप्राप्तिनिमित्तम् अपि वयं नाटकं पश्यामः एव। अतः समीचीनविकल्पत्र किं भवति? चतुर्थविकल्पः एव, एतानि सर्वाणि इति। विनोदजनननिमित्तम् इत्युक्ते आनन्दप्राप्तिनिमित्तं, हितोपदेशप्राप्तिनिमित्तं, विश्रान्ति इत्युक्ते शान्तिप्राप्तिनिमित्तम्। अतः समीचीनविकल्पत्र चतुर्थविकल्प, एतानि सर्वाणि इति। परवर्ती प्रश्नं प्रति गच्छामः। पञ्चमप्रश्नः अस्ति, व्याकरण अनुवाद विधि यस्मिन् विधे स्थूलात् सूक्ष्मं प्रति, सरलात् कठिनं प्रति, ज्ञातात् अज्ञातं प्रति, मनोविज्ञानात् विज्ञानं प्रति इत्यादीनि वैज्ञानिकनियमानां परिपालनं भवति, एषा विधि कया नाम्ना प्रसिद्धा? अत्र प्रश्नं करोति, व्याकरण अनुवाद विधि तु भवन्तः जानन्ति एव। व्याकरण अनुवाद विधि इत्युक्ते किं? तत्र ट्रान्स्लेशन् मेथड् अस्ति। ट्रान्स्लेशन् इत्युक्ते एतस्य प्रारम्भः भवति एव 1857 एव, यदा मेकाल् महोदय भारते एव अनुवादशिक्षणस्य आरम्भं करोति। भारते मेकाल् पद्धत्याः प्रारम्भः भवति, तस्मिन् काले एव व्याकरण अनुवादविधेः प्रारम्भः भारते भवति एव। तत्र सः किं चिन्तयति मेकाल् महोदय? संस्कृते ये ग्रन्थाः सन्ति तेषाम् अनुवादं भवतु आङ्ग्लभाषां प्रति, पुनश्च आङ्ग्लतः संस्कृतं प्रति अनुवादं भवतु। एतत् तस्य मुख्यं लक्ष्यम् आसीत्। तदेव परवर्ती समये तदेव किं परिवर्तनम् अभवत्? व्याकरण अनुवादविधि इत्युक्ते ट्रान्स्लेशन् मेथड् इति। अत्र किम् अस्ति? अत्र के नियमाः सन्ति? अत्र आगच्छति स्थूलात् सूक्ष्मं प्रति इत्युक्ते सम्पूर्णं संस्कृत अस्ति, तस्य परिवर्तनं भवति किं मातृभाषां प्रति, स्थूलात् सूक्ष्मं प्रति, सरलात् कठिनं प्रति, पुनश्च ज्ञातात् अज्ञातं प्रति, मनोविज्ञानात् विज्ञानं प्रति। एतादृशानि वैज्ञानिकनियमाः तत्र सन्ति एव। अत्र प्रश्नं करोति, एतस्याः अन्यनाम किम् अस्ति? व्याकरण अनुवादपद्धतेः अपरं नाम किम् अस्ति? समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अत्र अर्हन्ति। कामेण्ट् बाक्स् मध्ये स्वस्य उत्तरं लिखन्तु एव। अत्र चत्वारः सन्ति, भण्डारकरविधिः, निर्बोधविधिः, सरलाविधिः, व्याख्यानविधिः। समीचीनम् उत्तरं किं भवति? अत्र भवन्तः वक्तुं पारयन्ति एव। व्याकरण अनुवादविधेः अन्यनाम किम् अस्ति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति, व्याकरण अनुवादविधेः अन्यनाम किम् अस्ति इत्युक्ते अत्र समीचीनम् उत्तरं भवति भण्डारकरविधिः इति। किमर्थम् एतस्य नाम अन्यनाम भण्डारकरविधिः अस्ति इत्युक्ते अत्र तस्य कारणं भवति, भारते व्याकरण अनुवादपद्धतिः तु वैश्विकस्तरे इत्युक्ते सम्पूर्णविश्वे आरम्भः भवति एव, किन्तु एतस्य प्रारम्भः भारतवर्षे करोति डॉक्टर गोपालकृष्ण भण्डारकर महोदय। अतः तस्य नाम्ना एव परवर्ती समये तस्य नाम परिवर्तनं भवति, व्याकरण अनुवादपद्धतिस्थाने भण्डारकरपद्धतिः इति। 1857 तमे वर्षे प्रायः यावत् मम स्मरणे अस्ति, 1857 अथवा 56 तमे वर्षे एव एतस्य प्रारम्भः एव भवति भारतदेशे एव। एतस्य मुख्यं लक्ष्यं किम् आसीत्? नाम एतस्य मुख्यं लक्ष्यम् आसीत् एव यत्किमपि अस्ति तस्य अनुवादमेव भवतु, अनुवादद्वारा एव शिक्षणं भवतु, तेन छात्राणां बहु लाभः भवति इति। एतस्य प्रारम्भः कः करोति? भारतवर्षे भण्डारकर डॉक्टर गोपालकृष्ण भण्डारकर महोदय आरम्भं करोति एव। परवर्ती प्रश्नं प्रति गच्छामः। यदि शिक्षकः शिक्षणेन सह संवेगात्मकम् उष्णताम् अपि प्रतिपादयति तदा तस्य शिक्षणं भवति। इत्युक्ते वयं पाठयामः छात्रान्, अस्माकं पाठनसमये किं भवति, वयं छात्रान् किं कुर्मः, किञ्चित् मध्ये मध्ये उष्णतां दद्मः। इत्युक्ते तेषाम् उत्साहवर्धनार्थम् एकं वाक्यद्वयं वदामः, तेषाम् उत्साहवर्धनार्थं मध्ये उत्तमानि वाक्यानि, हितोपदेशकथाः, पुनश्च प्रेरणादायिकथाः वदति, तदा तस्य शिक्षणं कीदृशं भवति। यदा शिक्षकः एवं किं करोति, छात्राणां कृते उत्तमवाक्यानि वदति, तेषाम् उत्साहवर्धनार्थं प्रेरणादायिकथा वदति, तेन तस्य शिक्षणं कथं भवति इति प्रश्नमस्ति एव। मन्दं भवति, त्वरितं भवति, सामान्यं भवति, प्रभावी भवति। चिन्तयन्तु, मध्ये मध्ये शिक्षकः आगच्छति कक्षां प्रति समागत्य एकं महापुरुषस्य वाक्यं वदति, अथवा अस्माकं किञ्चित् प्रेरणा प्रदातुं तादृशी कानिचन वाक्यानि वदति, तेन कः लाभः भवति इति प्रश्नः अस्ति। अत्र पश्यामः चेत् अत्र समीचीनं विकल्पं भवति, तेन शिक्षणम् अस्माकं प्रभावी भवति। अस्माकं तेन किं भवति, शिक्षादानं प्रभावी भवति एव।
परवर्ती प्रश्नः अस्ति भाषणकौशलं सम्पादनाय साधनं विद्यते। भाषणकौशलस्य सम्पादनार्थं भाषणकौशलस्य विकासार्थम् इति वक्तुं शक्नुमः। एतेषु किं साधनमस्ति? कथाश्रवणं, पदक्रीडा, अभ्यासपठनं। भाषणकौशलस्य सम्पादनाय भाषणकौशलस्य विकासनिमित्तम् एतेषु किं साधनमेकं विद्यते? कथाश्रवणं, पदक्रीडा, अभ्यासपठनम्। अत्र पश्यामः चेत् समीचीनं विकल्पं भवति एव अभ्यासः इति। अभ्यास भाषणकौशलस्य सम्पादनार्थम् एकं साधनं किमस्ति? अभ्यासः। यावत् एकः छात्रः नाम वदति तस्य भाषणकौशलं तावदेव शुद्धं भवति। यदि सः अधिकं न वदति चेत् तस्य शुद्धता न आगच्छति। अतः भाषणकौशलसम्पादनाय साधनं किं नाम? अभ्यासः। अभ्यासं विना भाषणकौशलस्य विकासं न भवितुमर्हति। उदाहरणम् एव अहं यदा प्रारम्भिकसमये कुत्रचित् भाषणं कर्तुम् इष्टवान् तदा मनसि बहु कष्टमासीत्, बहु भयम् आसीत्। परवर्तिसमये अहं शनैः किञ्चित् भाषणं प्रारब्धवान् एव। इदानीम् अहं निश्चयेनैव निसङ्कोचतया यत्र कुत्रापि भवतु तत्र भाषणं कर्तुं शक्नोमि एव। अतः भाषणकौशलं सम्पादनाय साधनं किम् अस्ति इत्युक्ते अभ्यासः एव। अभ्यासद्वारा एव वयं भाषणकौशलस्य विकासं कर्तुं शक्नुमः एव। परवर्ती प्रश्नः अस्ति पद्यशिक्षणस्य कस्मिन् विधे प्रश्नः व्याकरणसम्बन्धिताः भवन्ति? अत्र प्रश्नं करोति पद्यशिक्षणविषये पुनश्च अस्ति पद्यशिक्षणाय तु पद्धतिः एका एव अस्ति, सा भवति अन्वयपद्धतिः। अन्वयपद्धतिः अपि द्विधा भवति, एकमस्ति खण्डान्वयः, अन्यमेकमस्ति दण्डान्वयः। अत्र प्रश्नं करोति कस्यां पद्धत्यां किं नाम प्रश्नः ये भवन्ति ते प्रश्नः व्याकरणयुक्ताः भवन्ति इति। पद्धतिः द्वयम् अस्ति एव, एकं खण्डान्वयः, अन्यमेकं दण्डान्वयः इति। किन्तु खण्डान्वयः दण्डान्वयः मध्ये कस्यां पद्धत्यां किं भवति? ये प्रश्नाः सन्ति ते प्रश्नाः व्याकरणयुक्ताः सन्ति इति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवितुम् अर्हन्ति? कस्यां पद्धत्यामेव प्रश्नाः अधिकाधिकः व्याकरणयुक्ताः भवन्ति इति। ये जानन्ति वा वदन्तु एव तत्र चाट् बाक्स् मध्ये। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति दण्डान्वयविधिः इति। दण्डान्वयविधिमध्ये भवन्तः पश्यन्तु, अत्र सम्पूर्ण श्लोकस्य अथवा सुभाषितस्य अथवा पद्यस्य सारांशः एव भवति एव। किन्तु खण्डान्वयमध्ये किम् अस्ति? अत्र प्रश्नोत्तरात्मकः अस्ति। एकः प्रश्नं करोति, अन्यम् उत्तरं ददाति, एकः प्रश्नः करोति, अपरम् उत्तरं ददाति। यथा एकं सुभाषितमहम् उक्तवान् एव, जलबिन्दुनिपातेन क्रमशः पूर्यते घट सकर्म सर्वविद्यानां धनस्य च धर्मस्य च। प्रश्नः आगच्छति का पतति इत्युक्ते जलबिन्दुः पतति। अनेन तु व्याकरणज्ञानं न प्राप्तं भवति, किन्तु तत्र व्याकरणज्ञानं सम्पूर्णरूपेण प्राप्तं भवति। यथा वदामः अत्र अथवा वक्तुं शक्नुमः अत्र समीचीनम् उत्तरं दण्डान्वयः इति। परवर्ती प्रश्नः अस्ति सामाजिकदृष्टिकोणशिक्षायाः प्रमुखम् उद्देश्यं भवति। सामाजिकदृष्टिकोणानुसारं शिक्षा प्रमुखम् उद्देश्यं किं भवेत्? धनार्जनम् अथवा व्यावसायिकशिक्षाप्रदानम्? अत्र प्रश्नः एकवारम् अवगच्छन्तु एव। सामाजिक इत्युक्ते सामाजिकदृष्टिकोणानुसारं शिक्षायाः प्रमुखम् उद्देश्यं किं भवेत्? अत्र शिक्षायाः प्रमुखम् उद्देश्यं किं भवेत्? अवकाशस्य सदुपयोगं, मानवजीवनस्य सर्वाङ्गीणविकासः। एवं प्रकारेण चत्वारि विकल्पाः सन्ति एव। सामाजिकदृष्टिकोणानुसारं शिक्षायाः प्रमुखम् उद्देश्यं किं भवेत्? वयं छात्रान् किमर्थं पाठयामः? ते अग्रे गत्वा धनार्जनं करिष्यन्ति तदर्थम्, अथवा ते व्यावसायिकशिक्षां प्राप्य ते अग्रे गत्वा व्यवसायं करिष्यन्ति तदर्थं पाठयामः, अथवा यदा कदापि अवकाशं ते प्राप्नुवन्ति तस्य सदुपयोगं करिष्यन्ति तदर्थं पाठयामः, अथवा तेषां मानवजीवनस्य सर्वाङ्गीणविकासाय वयं पाठयामः। पश्यामः चेत् तत्र समीचीनं विकल्पः भवति, चतुर्थविकल्पः एव, मानवजीवनस्य सर्वाङ्गीणविकासाय एव वयं छात्रान् एव पाठयामः। अस्माकं प्रमुखम् उद्देश्यं किमस्ति? मानवजीवनस्य सर्वाङ्गीणविकासः एव। वयं शिक्षां किमर्थं दद्मः? मानवजीवने इत्युक्ते छात्राणां यद् विकासः भविष्यति, स्वस्य जीवने सः यथा कथमपि विकासं करिष्यति तदर्थं वयं छात्रान् पाठयामः एव। परवर्ती प्रश्नं प्रति गच्छामः। कण्ठस्था तु या विद्या कस्य शिक्षणं पद्धत्याः मूलस्रोतः अस्ति? कण्ठस्थीकरणम् इत्युक्ते अस्माकं पद्धतिविषये यदि चर्चां कुर्मः, प्रारम्भिकसमये एव कण्ठस्थीकरणमेव मुख्यमासीत् एव। तत्र कण्ठस्थीकरणप्रणाली एव प्रमुखमासीत् एव। कण्ठस्था तु या विद्या कस्य शिक्षणपद्धत्याः मूलस्रोतः अस्ति?
पाठ्यपुस्तकपद्धति, प्रत्यक्षपद्धति, पाठशालापद्धति, समन्वयपद्धति। समीचीनम् उत्तरम् अत्र ये जानन्ति ते वक्तुम् अर्हन्ति एव। कंठस्था तु या विद्या कस्य शिक्षणपद्धत्या मूलस्रोतः अस्ति। पाठ्यपुस्तकपद्धति, प्रत्यक्षपद्धति, पाठशालापद्धति, समन्वयपद्धति। समीचीनं विकल्पं यदि अत्र पश्यामः अत्र समीचीनं विकल्पं भवति पाठशालापद्धति इति। पाठशालापद्धतिमध्ये किम् आसीत् अस्माकं तत्र प्रमुखं लक्ष्यमासीत् एव पाठशालापद्धतिमध्ये यत्किमपि अस्ति तत् कण्ठस्थे भवतु इति। प्रारम्भिकसमये अस्माकं शिक्षा कीदृशी आसीत् इत्युक्ते शिक्षककेन्द्रिता इत्युक्ते शिक्षकः यत् पाठयति तदेव मुख्यमासीत्। परवर्ती समये शिशुकेन्द्रिता, इदानीम् उभयकेन्द्रिता इत्युक्ते शिक्षककेन्द्रिता अस्ति, छात्रकेन्द्रिता अपि अस्ति एव। अत्र प्रश्नः आसीत् एव कण्ठस्था तु या विद्या कस्य शिक्षणपद्धत्या एव मूलस्रोतः आसीत् इत्युक्ते पाठशालापद्धत्या। पाठशालापद्धत्या एव एकम् अंशमेव आसीत् एव। परवर्ती प्रश्नः अस्ति अधोक्ता विधयः काठिन्यनिवारणविधयः इति नाम्ना प्रसिद्धा। अधोक्ता विधयः अधः केचन विधयः सन्ति एव, तेषु काठिन्यनिवारणविधिः नाम्ना का प्रसिद्धा अस्ति। यदा पश्यन्तु वयं विषयं पाठयामः एव, विषयपाठनसमये एकं कठिनबिन्दुः आगच्छति एव। कठिनबिन्दोः निवारणार्थं वयं किं कुर्मः इति प्रश्नः अत्र आगच्छति एव। उद्बोधनविधिं दद्मः इत्युक्ते तं बिन्दुम् आधारीकृत्य वयम् उद्बोधनं दद्मः अथवा प्रवचनं दद्मः अथवा स्पष्टीकरणं कुर्मः अथवा एते सर्वे एवं प्रकारेण चत्वारि विकल्पाः सन्ति। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति एते सर्वे, एते त्रयः अथवा एते सर्वे इति। इत्युक्ते वयं छात्राणां काठिन्यनिवारणार्थं छात्राणां कृते वयम् उद्बोधनं दद्मः, येन छात्राः उद्बोधिताः भूत्वा अपि अग्रे नाम तेषां कष्टशब्दस्य निवारणं करिष्यन्ति। प्रवचनं दद्मः, तत् पदम् आधारीकृत्य प्रवचनं दत्वा अपि छात्राणां संशयस्य दूरीकरणं कुर्मः, स्पष्टीकरणं कुर्मः, यत्रापि संशयः भवति तत्र स्पष्टतां दद्मः। अतः समीचीनम् उत्तरं भवति एते त्रयः इति। अधोक्तविधयः इत्युक्ते एते इमे ये खलु विधयः सन्ति तेषु विधिषु उत्तमविधिः का अस्ति इत्युक्ते एते त्रयः एव। उद्बोधनविधिः, प्रवचनविधिः, स्पष्टीकरणविधिः। अनेन एव छात्राणां काठिन्यनिवारणं वयं कर्तुं शक्नुमः एव। इतोपि वयं व्याकरणद्वारा अपि कर्तुं शक्नुमः। वाक्यरचनाविधिः अथवा प्रतिशब्द, विपरीतशब्द, अनेनापि वयं नाम छात्राणां संशयनिवारणं कर्तुं शक्नुमः एव। परवर्ती प्रश्नं प्रति गच्छामः। उच्चारणशिक्षणे अनुवाचनं, प्रश्नोत्तर, काठिन्यनिवारणम् आदीनां च सोपान अवसरे शिक्षकेन का विधिः अनुसरणीयः। प्रश्नोत्तर, व्यवहार, अनुकरण, परिष्कार। उच्चारणशिक्षणम् इदानीं शिक्षकः करोति इत्युक्ते छात्राः कथं पुस्तकं पठन्ति, तेषां कुत्र संशयः भवति, एतेषां सः तत्र परिमार्जनं करोति। उच्चारणशिक्षणसमये सः किं करोति, अनुवाचनं करोति इत्युक्ते वाचनत्रयं भवति। एकं भवति क्षम्यताम् आदर्शवाचनम्। आदर्शवाचनं शिक्षकः करोति, आदर्शवाचनं शिक्षकस्य कार्यं भवति। अनुवाचनम् इति अस्ति, अनुवाचनं द्वितीयं भवति, अनुवाचनं छात्राः कुर्वन्ति। अनुवाचनं पुनः अस्ति मौनवाचनं। मौनवाचनमपि कः करोति, छात्राः एव कुर्वन्ति। वाचनत्रयं भवति, नाम प्रारम्भिकसमये आदर्शवाचनं यत् खलु शिक्षकः करोति, अनुवाचनं करोति एव छात्राः कुर्वन्ति, मौनवाचनमपि छात्राणामेव कार्यं भवति एव। अस्तु, किम् अत्र प्रश्नमस्ति, प्रश्नः अस्ति अनुवाचनम् अनन्तरम् अस्ति प्रश्नोत्तरः। उच्चारणशिक्षणसमये अनुवाचनविषये ज्ञातवन्तः, प्रश्नोत्तरद्वारा अपि छात्राः कथम् उच्चारणं कुर्वन्ति तदपि द्रष्टुम् वयं शक्नुमः। काठिन्यनिवारणद्वारा अपि छात्राणाम् उच्चारणविषये ज्ञातुं पारयामः। एते सर्वे सोपानानि कस्यां विधे एव अस्ति इति प्रश्नं करोति, कस्यां विद्यामेव आगच्छति, अतः कस्याः विधे एव अनुसरणं करोति इति प्रश्नमस्ति एव। प्रश्नोत्तरविधिमध्ये अनुवाचनं न आगच्छति, अतः अयं विकल्पः अशुद्धं भवति। व्यवहारविधिः अपि न भवति, अनुकरणमध्ये प्रश्नोत्तरं काठिन्यनिवारणं न आगच्छति, अतः समीचीनं विकल्पः किम् अस्ति, परिष्कारविधिः इति। परिष्कारविधिः अथवा परिष्कारपद्धतिद्वारा वयम् अनुवाचनं, प्रश्नोत्तरः, काठिन्यनिवारण इत्यादि विषये नाम छात्राणां शुद्धतां कर्तुं शक्नुमः एव। परवर्ती प्रश्नं प्रति गच्छामः। पाठ्यपुस्तकस्य प्रारम्भाय छात्राणां वयं पूर्वज्ञानस्य आधारितप्रश्नाः कथ्यन्ते। यदा कदापि भवन्तः नाम मोडेल् क्लास् यदि नीतवन्तः अथवा डेमो क्लास् दत्तवन्तः अथवा विद्यालयेषु पाठयन्ति,
तस्मिन् समये भवन्तः पश्यन्ति पाठ्यपुस्तकस्य प्रारम्भात् पूर्वम् इत्युक्ते विषयपाठनात् पूर्वं छात्राणां ये छात्राः सन्ति तेषां पूर्वज्ञानस्य आधारितप्रश्नाः भवन्तः पृच्छन्ति एव। इत्युक्ते विषयः अस्ति तेषां दशहरा उत्सवः इति। अनन्तरं भवन्तः प्रश्नं कुर्वन्ति अस्माकं देशस्य नाम भारतम् अस्ति। भारते के प्रमुखपर्वाः सन्ति तत्र छात्राः वदन्ति दश नाम स्वाधीनतादिवसः, गणतन्त्रदिवसः, गणेशपूजा, दशहरा पर्व। अनन्तरं भवन्तः पृच्छन्ति अच्छा दशहरा पर्वे भवन्तः किं पर्वणि भवन्तः किं किं कुर्वन्ति इत्युक्ते पूर्वज्ञानं किञ्चित् भवति एव। पाठ्यपुस्तकस्य प्रारम्भात् पूर्वं विषयपाठनात् पूर्वं शिक्षक ये पूर्वज्ञान आधारित प्रश्न यदा पृच्छति तादृशः प्रश्नः कीदृशः भवन्ति अतः कस्मिन् भागे आगच्छन्ति इति। प्रस्तावनात्मकप्रश्नः, आवृत्त्यात्मकप्रश्नः, निदानात्मकप्रश्नः, बोधात्मकप्रश्नः। प्रश्नानां विषये यदि नाम विभाजनं कुर्मः, प्रारम्भिकसमये अस्ति प्रस्तावना, पुनश्च अस्ति आवृत्ति, अन्ते आगच्छति निदानात्मक, ततः पूर्वं भवति तृतीयस्थाने बोधात्मकप्रश्नः इति। अत्र पश्यामः चेत् पाठ्यपुस्तकस्य प्रारम्भात् पूर्वं शिक्षकः यान् प्रश्नान् पृच्छति ते प्रश्नाः आगच्छन्ति प्रस्तावनात्मक प्रश्नाः भवन्ति, प्रस्तावनाकौशलमध्ये एव आगच्छन्ति। अतः समीचीनविकल्पः अत्र किं भवति प्रस्तावनात्मक इति। प्रस्तावनामध्ये वयं छात्रान् केचन नूतनप्रश्नान् पृच्छामः, ये प्रश्नाः खलु वयं पाठितवन्तः अथवा अस्माकं विषयेन सह सम्बन्धितः अस्ति। परवर्ती प्रश्नः अस्ति भाषाशिक्षणकौशलेषु अन्तिमं कौशलम् अस्ति। अत्यन्तसरलः प्रश्नः अस्ति, अतः एतस्मिन् विषये बहु व्याख्यां न करोमि। भाषाशिक्षणकौशलेषु अन्तिमं कौशलं किम् अस्ति? पठनम्। अत्र मकारस्य कदाचित् लोपः अभवत् एव, अस्तु हलन्त इत्यस्य। भाषाकौशलेषु अन्तिमं कौशलमस्ति पठनं, लेखनं, भाषणं, श्रवणं। पश्यामः चेत् अत्र समीचीनविकल्पः भवति एव लेखनम् इति। अत्यन्तम् अन्तिमं कौशलमस्ति, यतोहि अत्यन्तं कष्टदायकमपि भवति। भाषाशिक्षणकौशलेषु अन्तिमं कौशलं किमस्ति? लेखनमेव भाषाशिक्षणक्षेत्रे अन्तिमं कौशलं भवति। प्रथमं कौशलम् अस्ति श्रवणं, द्वितीयं कौशलम् अस्ति भाषणं, तृतीयम् अस्ति पठनं, चतुर्थम् अथवा अन्तिमं भवति एव लेखनम् इति। समीचीनविकल्पः अत्र किं भवति? लेखनम् इति। कदाचित् एतादृशः प्रश्नः अपि CST मध्ये आगच्छति एव, अतः भवन्तः सम्यक् रूपेण पश्यन्तु एव, पठन्तु अपि। परवर्ती प्रश्नः अस्ति व्याकरणशिक्षणविधिषु एषा विधिः न परिगण्यते। यदा वयं व्याकरणं पाठयामः तस्मिन् समये व्याकरणपाठदान अथवा व्याकरणशिक्षादानसमये व्याकरणविधिषु एषा विधिः न भवति। अभिनयविधि, आगमनविधि, निगमनविधि, आरोहपद्धति। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। अत्र यदा वयं व्याकरणं पाठयामः तस्मिन् समये पद्धतिद्वयं प्रचलति, एकमस्ति आगमनम्, अपरम् एकमस्ति निगमनं। तस्यैव अन्य एकं नाम भवति एव आगमनविधेः एव आरोहपद्धतिः इति, अथवा निगमनपद्धतेः अपरम् एकं नाम अस्ति एव अवरोह इति। आगमनपद्धतेः अन्य नाम किम् अस्ति? आरोह इति। निगमनपद्धतेः अथवा निगमनविधेः एव अन्य नाम अस्ति एव अवरोहविधिः इति। अतः व्याकरणे यदा वयं पाठयामः एतेषां विधीनां प्रयोगं कुर्मः एव। अतः अत्र समीचीनम् उत्तरं किम् अस्ति? अभिनयविधि। अभिनयविधिद्वारा व्याकरणशिक्षादानं न भवति एव। अभिनयविधिद्वारा वयं किं कर्तुं शक्नुमः? अभिनयविधिद्वारा वयं छात्राणां कृते अभिनयविधिद्वारा वयं ये छात्राः सन्ति तेषां भाषणकौशलस्य विकासं कर्तुं शक्नुमः। अतः अभिनयविधिद्वारा व्याकरणशिक्षादानं न भवति। परवर्ती प्रश्नं प्रति गच्छामः। षोडशप्रश्नः अस्ति अध्यापकेन काव्यमयं वातावरणं कस्याः पाठ्ययोजनायां भवेत्? अध्यापकः काव्यमयं वातावरणं कस्यां पाठ्ययोजनायां भवेत्? व्याकरणपाठ्ययोजनायां, नाटकपाठ्ययोजनायां, पद्यपाठ्ययोजनायां, गद्यपाठ्ययोजनायां। यदि भवन्तः काव्यमयं परिवेशं निर्मातुम् इच्छन्ति, काव्यमय वातावरणं यदि भवन्तः निर्मातुम् इच्छन्ति, तदर्थं यदि भवन्तः व्याकरणं पाठयन्ति चेत् परिवेशः कदाचित् काव्यमयं भविष्यति वा? न, व्याकरणयुक्तः भविष्यति। अत्र सर्वे छात्राः व्याकरणविषये एव चिन्तयिष्यन्ति, अतः प्रथमविकल्पः न भवति एव। द्वितीयविकल्पं पश्यन्तु नाटकपाठ्ययोजनायां। नाटकमध्ये काव्य अस्ति, गद्य अस्ति, पद्य अस्ति, सर्वम् आगच्छति एव। अतः नाटकपाठ्ययोजनायाम् अपि काव्यमय वातावरणं निर्मातुं भवन्तः न शक्नुवन्ति, अतः द्वितीयविकल्पः अपि अशुद्धं भवति एव। परवर्ती समये अस्ति पद्यपाठ्ययोजनायां।
पद्यपाठयोजना मध्ये भवन्तः काव्यं पद्यं मध्ये एकम् अंशः अस्ति काव्यं पुनश्च सुभाषितं गीतम् इमे सर्वे एव आगच्छन्ति तत्र एव एते सर्वे एव तत्र सन्ति एव अतः अत्र समीचीनविकल्पः कः भवति पद्यम् इदानीं भवन्तः पश्यन्तु काव्यमयवातावरणं निर्मातुम् इच्छन्ति तदर्थं वयं जयदेवस्य गीतगोविन्दं श्रावयिष्यन्ति अथवा तत्र गत्वा भवन्तः अभिज्ञानशाकुन्तलस्य नाटकस्य परिवेषणं करिष्यन्ति निश्चयेन भवन्तः गीतगोविन्दमेव श्रावयिष्यन्ति गद्यपाठयोजना अस्ति अतः कादम्बरी तत्र चालयिष्यन्ति अथवा एकं गीतं चालयिष्यन्ति निश्चयेन गीतमेव अतः गद्यपाठयोजना अपि न चलति एव अतः सम्यक् विकल्पः अत्र किं भवति पद्यपाठयोजनायां यदि काव्यमय वातावरणं वयं निर्मातुम् इच्छामः तदर्थं वयम् अस्माकं पाठयोजना कीदृशी भवेत् गद्यात्मकपाठयोजना भवेत् एव अतः समीचीनविकल्पः अत्र क्षम्यतां पद्यात्मक अतः अस्माकं पाठयोजना पद्यात्मक भवेत् पद्यपाठयोजना भवेत् एव परवर्ती प्रश्नं प्रति गच्छामः विचारसम्प्रेषणस्य प्रभावी माध्यमो अस्ति विचारसम्प्रेषणार्थं प्रभावी माध्यमो को अस्ति अभिव्यक्ति शैली कौशलं भाषा स्वस्य विचार स्वस्य चिन्तनस्य अभिव्यक्तिनिमित्तं सरलः मार्गः कः भवति भाषा एव भाषाद्वारा वयम् अस्माकं विचारस्य सम्प्रेषणं कुर्मः यथा पश्यन्तु अहम् इदानीं यत् किमपि वदामि तस्य मम माध्यमः कः अस्ति भाषा अस्ति अहं संस्कृतद्वारा एव मम विचारम् अग्रे सम्प्रेषयामि मम समीपे यदि भाषा न भवति किं वा अहं मम चिन्तनम् अग्रे प्रेषयितुं शक्नोमि वा सम्प्रेषणं कर्तुं शक्नोमि वा न अतः अत्र समीचीनविकल्पः भवति भाषा इति अभिव्यक्तिः एव किं भवति सम्प्रेषणस्य एकं पर्यायवाची शब्दः अस्ति अतः अभिव्यक्तिः न भवितुम् अर्हति शैली भाषा नास्ति चेत् शैलीद्वारा कर्तुं न शक्नुमः शैलीद्वारा कदाचित् भवितुम् अर्हति किन्तु सम्पूर्णरूपेण शैलीद्वारा भविष्यति इत्यपि निर्धारितं नास्ति एव अतः अयं विकल्पः अपि न भवति एव कौशलद्वारा अपि न भवति यदि मुख्यभाषा नास्ति इदानीं चिन्तयन्तु भवन्तः गतवन्तः तमिल्नाडुं प्रति तमिल्नाडुमध्ये भवन्तः निवसन्ति तस्मिन् स्थाने भवन्तः स्वस्य विचारं सम्प्रेषयितुम् इच्छन्ति किन्तु तमिल्नाडुमध्ये भवन्तः भाषां न जानन्ति हिन्दीभाषां न जानन्ति आङ्ग्लभाषां न जानन्ति तमिळ्भाषामपि न जानन्ति इदानीं भवन्तः स्वस्य अभिव्यक्तिं कथं सम्प्रेषयिष्यन्ति तदर्थं किम् आवश्यकम् अथवा का आवश्यकी भवति भाषा आवश्यकी भवति एव विचारसम्प्रेषणार्थं यदि किमपि आवश्यकं भवति तत् सः भवति एव भाषा एव भाषां विना वयं कदापि अस्माकं चिन्तनम् अग्रे प्रकटयितुं न शक्नुमः एव परवर्ती प्रश्नः अस्ति सामान्यतः अनुवादस्य कति भेदाः भवन्ति अनुवादः जानन्ति एव मुख्यरूपेण अनुवादस्य कति भेदाः सन्ति 4 3 5 7 समीचीनम् उत्तरं वदन्तु ये जानन्ति सामान्यतः अनुवादस्य कति भेदाः सन्ति अत्र समीचीनम् उत्तरं भवति 3 इति अनुवादक्षेत्रे 3 विधयः सन्ति इत्युक्ते प्रारम्भिकसमये आक्षरिक अनुवादः द्वितीयं भवति भावानुवादः तृतीयभागः किम् अस्ति भवन्तः वदन्तु यतोहि अनुवादविषयं पूर्वम् उक्तवान् आसीत् अतः तत्र भागत्रयं भवति सामान्यतः अनुवादस्य भेदाः 3 अतः एकं भवति अक्षरानुवादः द्वितीयं भवति भावानुवादः तृतीयं किमस्ति अग्रे भवन्तः तत् कामेण्ट् बाक्स् मध्ये वदन्तु अन्यथा अहं वीडियो अन्ते एव वदामि अनुवादस्य तृतीयभेदः कः अस्ति इति परवर्ती प्रश्नः प्रति गच्छामः NCERT क्षम्यताम् NCERT एतस्य संस्थायाः क्षम्यताम् अत्र पुनरेकवारं लिखामि सम्यक् रूपेण अत्र कदाचित् हिन्दीभाषा भवति चेत् भवन्तः ज्ञातुं न पारयन्ति अतः NC पुनश्च अस्ति ERT NCERT इति संस्था कस्मिन् क्षेत्रे कार्यं करोति राष्ट्रीयशिक्षाक्षेत्रे राष्ट्रीयशैक्षिक अनुसन्धान प्रशिक्षण परिषद राष्ट्रीययुवाशिक्षणक्षेत्रे अथवा राष्ट्रीयविश्वविद्यालयक्षेत्रे विश्वविद्यालयक्षेत्रे UGC कार्यं करोति यूनिवर्सिटी ग्रांट कमिशन इदानीं तु तत्र नाम अपि सामान्य परिवर्तनं UGC एव विश्वविद्यालयक्षेत्रे कार्यं करोति राष्ट्रीयशिक्षाक्षेत्रे अथवा राष्ट्रीयशैक्षिक अनुसन्धान प्रशिक्षण परिषद क्षेत्रे अथवा राष्ट्रीययुवाक्षेत्रे कस्मिन् क्षेत्रे एव NCERT इति संस्था कार्यं करोति इति प्रश्नः अस्ति एव समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव अत्यन्तमहत्त्वपूर्णः प्रश्नः अस्ति एवं नास्ति यद् केवलं CBT निमित्तं प्रश्नः समानरूपेण बहुषु CTET मध्ये अपि आगच्छति एव समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव एषा संस्था कुत्र कार्यं करोति NCERT कुत्र कार्यं करोति पश्यामः चेत् तत्र समीचीनं विकल्पः भवति राष्ट्रीयशैक्षिक अनुसन्धान प्रशिक्षण परिषद एव
राष्ट्रीयशैक्षिक अनुसन्धान प्रशिक्षण परिषद एव भवति NCERT। एन् इत्युक्ते राष्ट्रीय नेशनल काउन्सिल ऑफ एजुकेशन रिसर्च ट्रेनिंग सेंटर, एवं तस्य एव पूर्णं न भवति आङ्ग्लभाषया नेशनल काउन्सिल ऑफ एजुकेशन रिसर्च ट्रेनिंग सेंटर इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्न मूल्यांकन संपर्के अस्ति। अधिवक्ता परीक्षा मौखिक नास्ति। यद् अधिवक्ता परीक्षा भवति सा परीक्षा मौखिकं न भवति। तर्हि कीदृशी परीक्षा अस्ति? शलाका परीक्षा। परीक्षणविषये तु जानन्ति एव, परीक्षा द्विधा भवति, एकं लिखितं मौखिकं। लिखितमध्ये निबन्धात्मक पुनश्च वस्तुनिष्ठात्मक भवति। तद्वदेव मौखिकपरीक्षा अपि भिन्नभिन्नरूपेण भवति। एका भवति शलाकापरीक्षा, शास्त्रार्थपरीक्षा, साक्षात्कारपरीक्षा, नीलपत्रनिर्माणपरीक्षा। नीलपत्रनिर्माणं तु ब्लू प्रिंट भवति, लिखितपरीक्षा भवति। किन्तु अन्यत्रयं शास्त्रार्थ भवतु, शलाकापरीक्षा भवतु अथवा साक्षात्कारपरीक्षा, एते सर्वे एव भवति मौखिकपरीक्षा एव। अत्र प्रश्नः अस्ति अधिवक्तापरीक्षा मौखिकपरीक्षा नास्ति, एषा भवति साक्षात्कारपरीक्षा। अधिवक्ता इत्युक्ते वकील यः भवति सः ततः पूर्वं सः किं करोति? साक्षात्कार ददाति एव। साक्षात्कारम् अनन्तरमेव सः वकील एव भवति एव। अतः समीचीनविकल्पः अत्र तृतीयविकल्पः। शलाकापरीक्षा शास्त्रार्थसमये प्रचलति। एकं लघुकाष्ठखण्डम् अध्यापकः अथवा आचार्यपुस्तकस्य मध्ये स्थापयति, अनन्तरं तं पृष्ठम् उद्घाटयति, अनन्तरं तत्र एकं वाक्यं वदति, तं वाक्यम् अनुसृत्य एव छात्र उत्तरं वदति एव। अतः समीचीनविकल्पः अत्र भवति साक्षात्कारपरीक्षा इति। परवर्ती प्रश्नं प्रति गच्छामः। विन्यासप्रेरणकौशलस्य अपरनाम अस्ति। विन्यासप्रेरणकौशलस्य अन्यनाम किमस्ति? प्रश्नोत्तरकौशलं, प्रस्तावनाकौशलं, अन्वेक्षणं, प्रधानकौशलं, श्यामपट्टकौशलं। समीचीनम् उत्तरम् अत्र किं भवति? भवन्तः वक्तुम् अर्हन्ति एव। विन्यासप्रेरणकौशलस्य अन्यनाम किमस्ति इति। प्रश्नोत्तर प्रस्तावनात्मककौशलम्, अन्वेषण प्रधानकौशलं, श्यामपट्टकौशलं। विन्यासकौशलस्य अन्यनाम किम् अस्ति? समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। विन्यासकौशलस्य अन्यनाम किम् अस्ति इति पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति प्रस्तावनात्मककौशलं। प्रस्तावनामध्ये किं भवति? सम्पूर्णप्रश्नस्य एव तत्र विन्यासं करोति, इत्युक्ते विषयस्य विन्यासं तत्र भवति। अतः समीचीनविकल्पः अत्र प्रस्तावनाकौशलम् इति भवति। परवर्ती प्रश्नः अस्ति व्यवहारकौशलम् इत्यस्य गुणस्य ग्रहणं कस्मात् विधे भवति? व्यवहारकौशलस्य ग्रहणं कस्मिन् विधे भवति इति प्रश्नः अस्ति एव। पाठ्यपुस्तकविधितः, व्याकरण अनुवादविधितः, पाठशालाविधितः अथवा प्रत्यक्षविधितः। पश्यामः चेत् तत्र समीचीनं विकल्पं भवति व्यवहारकौशल इत्यस्य गुणस्य यदि कस्मिंश्चित् विधेः ग्रहणं भवति तर्हि सा विधिः भवति प्रत्यक्षविधिः। प्रत्यक्षविधिमध्ये एव व्यवहारकौशलस्य एव प्रयोगः भवति एव। व्यवहारस्य कौशलस्य प्रयोगः कुत्र भवति अथवा गुणस्य कस्यां विधेः भवति इत्युक्ते प्रत्यक्षविधितः एव भवति। प्रत्यक्षविधिमध्ये व्यवहारकौशलस्य प्रयोगो भवति। प्रत्यक्षमध्ये पश्यन्तु, यद् शिक्षकः संस्कृते वदति, यद् प्रत्यक्षमध्ये तु कथं शिक्षादानं दातव्य इत्युक्ते या भाषा अस्ति अथवा यः विषयः अस्ति, विषयः तु नास्ति, या भाषा अस्ति तया भाषा एव पाठनीयं। चिन्तयतु, आङ्ग्लभाषा अस्ति, आङ्ग्लद्वारा पाठनीयं, संस्कृतम् अस्ति, संस्कृतद्वारा पाठनीयम्। अतः व्यवहारकौशलस्य इत्युक्ते तत्र छात्रः संस्कृतेन वदति, संस्कृतेनैव लिखति, संस्कृतेन पठति, अनेन तस्य विकासः भवति एव। अतः व्यवहारकौशल कस्यां विधेः ग्रहणं भवति इत्युक्ते प्रत्यक्षविधिमध्ये एव ग्रहणं भवति। परवर्ती प्रश्नं प्रति गच्छामः। प्रोफेसर BP वकील महोदयेन का विधि प्रतिपादिता? प्रत्यक्षविधि, व्याकरण अनुवादविधि, पाठ्यपुस्तकविधि, व्याख्याविधि। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति प्रोफेसर BP वकील महोदयः प्रत्यक्षविधेः एव आरम्भं करोति एव। समीचीनम् उत्तरम् अत्र भवति प्रत्यक्षविधिः इति। प्रोफेसर वकील महोदयेन प्रारब्धः विधिः भवति प्रत्यक्षविधिः। व्याकरण अनुवादविधिः अशुद्धं भवति, यतो व्याकरणानुवादविधेः आरम्भकर्ता भवति एव डॉक्टर गोपालकृष्ण भण्डारकर महोदय। पाठ्यपुस्तकविधिः अपि न भवति, व्याख्याविधिः अपि न भवति। समीचीनविकल्पः अत्र प्रत्यक्षपद्धतिः इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। हर्वटीयपञ्चपदी इत्यस्य विधेः विकसितं रूपं किम्? हर्वटीयपञ्चपद्धति तु भवन्तः जानन्ति एव। हर्वटीय महोदयद्वारा विकसितं विधिः भवति। शिक्षादानार्थं पञ्च पद्धतीनां सः प्रयोगं करोति। अतः तस्य विकसितं रूपम् अत्र किम् अस्ति इति प्रश्नं करोति एव।
किञ्चित् एतद् अवगच्छन्तु एव। अत्र के नाम पञ्चपद्धतिषु के भवन्ति। प्रारम्भिकसमये प्रस्तावना इत्यस्य प्रारम्भिकसमये आगच्छति। तदुपरान्त उपस्थापनं, विषय उपस्थापनं भवतु। पुनश्च अस्ति तुलना, सामान्यीकरण, पुनश्च प्रयोगः। सामान्यीकरण इत्युक्ते अनन्तरं भवति प्रयोगः अथवा मूल्याङ्कनम् इति वक्तुमपि शक्नुमः एव। हर्वटीय पञ्चपद्धति इत्यस्य विधेः विकसितं रूपं किम् अस्ति? पश्यामः चेत् तत्र समीचीनविकल्पः भवति एव मूल्याङ्कनविधिः इति। हर्वटीय पञ्चपद्धतेः विकसितं रूपम् अस्ति मूल्याङ्कनविधिः इति। परवर्ती प्रश्नं प्रति गच्छामः एव। भाव अभिव्यक्तेः सर्वोत्तमसाधनं विद्यते। भाव अभिव्यक्तिनिमित्तं सर्व उत्तमं साधनं किम् अस्ति? व्याकरणं, सूत्रं, भाषा, श्लोकः। स्वस्य भावं यदि भवन्तः प्रकटयितुम् इच्छन्ति तदर्थं किम् आवश्यकं? व्याकरणज्ञानं न आवश्यकं, सूत्रमपि न आवश्यकं, आवश्यकं चेत् किम् आवश्यकं? भाषा आवश्यकी भवति। यदि भवन्तः स्वस्य भावं यदि प्रकटयितुम् इच्छन्ति तदर्थं भाषा आवश्यकी एव। यथा भवन्तः इदानीं चिन्तयतु, आङ्ग्लप्रदेशं गच्छति, इङ्ग्लेण्ड् प्रति गच्छन्ति, तत्र स्वस्य भावं प्रकटयितुं भवन्ति इच्छन्ति, तदर्थम् आङ्ग्लभाषा व्याकरणं न आवश्यकं, व्याकरणस्य सूत्रमपि न आवश्यकं, श्लोकः अपि न आवश्यकः। अतः आवश्यकं चेत् किम् आवश्यकम् अथवा का आवश्यकी भवति? भाषा एव आवश्यकी भवति एव। समीचीनविकल्पः अस्ति भाषा इति। परवर्ती प्रश्नं प्रति गच्छामः एव। संस्कृतभाषायाः शिक्षणाय कौशलानां स्वाभाविकक्रमः विद्यते। इत्युक्ते भाषाकौशलानां क्रमविषये अत्र प्रश्नं करोति एव। संस्कृतभाषायाः शिक्षणाय कौशलानां स्वाभाविकक्रमः क्रः। अत्र पश्यामः चेत् तत्र भाषाकौशलानि, चत्वारि भाषाकौशलानि सन्ति, तेषां क्रमः एवं भवति। प्रारम्भिकसमये श्रवणं, द्वितीये भाषणं, तृतीये पठनं, चतुर्थे लेखनम्। अत्र तद्वदेव पश्यामः चेत् समीचीनविकल्पः भवति प्रथमविकल्पे, प्रथमेव अस्ति श्रवणं, भाषणं, पठनं, लेखनम्। अतः समीचीनविकल्पः कः अस्ति? प्रथमविकल्पः एव। परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतशिक्षणस्य प्रयासः स्यात्। अस्माकं संस्कृतशिक्षणस्य प्रयासः कीदृशः भवेत्? ऊर्ध्वमुखः, अधोमुखः, अन्तर्मुखः, निम्नमुखः। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति संस्कृतशिक्षणस्य प्रयासः सर्वदा ऊर्ध्वमुखः भवेत्। यथा छात्राः ऊर्ध्वगामी भविष्यन्ति, स्वस्य शिक्षणं समाप्य अग्रे यथा ते गमिष्यन्ति, तदर्थम् अस्माकं संस्कृतशिक्षणस्य प्रयासः सर्वदा ऊर्ध्वमुखः भवेत् एव। परवर्ती प्रश्नं प्रति गच्छामः। गुरुः आदौ नियमपूर्वकपाठः। शिक्षकः प्रारम्भिकसमये नियमपूर्वकं यदा पठति तदा किं भवति? तत्र पश्यामः चेत् समीचीनविकल्पः भवति गुरोः आदौ नियमपूर्वकपाठः भवति आदर्शवाचनं। वाचनं त्रिविधं भवति। एकं भवति आदर्शवाचनं, द्वितीय अनुवाचनं, तृतीय भवति मौनवाचनं। मौनवाचनम् अन्ते भवति एव। अस्तु, प्रश्नः आसीत् गुरोः आदौ नियमपूर्वकपाठः आदर्शवाचनम् इति। परवर्ती प्रश्नं प्रति गच्छामः। प्रबन्धलेखः क्रियते श्रुतलेखनविधिना, अनुलेखविधिना, प्रतिलेखविधिना, रचनालेखविधिना। समीचीनम् उत्तरं यद् भवति तद् भवन्तः वक्तुम् अर्हन्ति एव। प्रबन्धलेखः कुत्र क्रियते? लेखनकौशलसम्पर्के अस्ति। उत्तरम् एकवारं वदामि। प्रबन्धलेखः भवति रचनालेखविधिमध्ये। लेखनं चतुर्विधं भवति। एकं भवति प्रारम्भिकसमये भवति अनुलेखः, परवर्तिसमये भवति प्रतिलेखः, तृतीय श्रुतलेखः, चतुर्थं भवति रचनालेखः। एवं प्रकारेण लेखनकौशलस्य विकासार्थं चत्वारि सोपानानि सन्ति। अनुलेख, प्रतिलेख, श्रुतलेख, रचनालेख। अनुलेखमध्ये अनुकरणं कृत्वा लिखति, प्रतिलेखमध्ये प्रतिलेखनं करोति, उपरि यद् अस्ति तदेव दृष्ट्वा लिखति। अतः कदाचित् नैकेषु स्थानेषु प्रतिलेख प्रथमे अस्ति, अनुलेख द्वितीये अस्ति, तृतीये एव श्रुतलेखः अस्ति, चतुर्थे एव रचनालेखः अस्ति। परवर्ती समये प्रतिलेख यथा अस्ति इत्युक्ते हस्तलिपिमध्ये यथा वयं लिखामः तद्वदेव। श्रुतलेख श्रुत्वा लेखनम् अस्ति, श्रुतलेख अन्ते अस्ति, यदा स्वस्य भावप्रकटनार्थं रचनालेखः भवति। परवर्ती प्रश्नं प्रति गच्छामः। अक्षरस्य अनुकरणे विहितः लेखः कः? अक्षरम् अनुकरणं कृत्वा यदा लिखामः सः लेखः कीदृशलेखः अस्ति? अत्र पश्यामः चेत् समीचीनं विकल्पम् अस्ति अनुलेखः अस्ति। अक्षरस्य अनुकरणेन विहितः लेखः भवति अनुलेखः। अनुकरणं कृत्वा लिखामः अतः अनुलेखः अस्ति। हस्तलिपि भवति प्रति, यथा डब्लु इति अस्ति तस्य अधः वयं किं कुर्मः? डब्लु इति वारं वारं लिखामः। एतत् किम् अस्ति? हस्तलिपिमध्ये भवति। अतः समीचीनविकल्पः अत्र प्रतिलेखः अपि न भविष्यति, अनुलेखः भवति। श्रुतलेखः श्रुत्वा लिखामः, अतः श्रुत्वा यद् वयं श्रुतवन्तः तदेव लिखामः, अतः श्रुतलेखः अपि नास्ति, रचनालेखः अपि न भवति, यतोहि रचना तु स्वस्य चिन्तनस्य परिप्रकाशनं भवति। अतः समीचीनविकल्पः भवति अनुलेखः इति।
मित्राणि एतद् अद्यतनसत्रम् आसीत् यत्र वयं मुख्यतः 30 प्रश्नानां विषये चर्चां कृतवन्तः। अद्य कक्षाकालः किञ्चित् अधिकः भवति एव। अग्रे प्रयासं कुर्मः यथा कथञ्चित् अपि समयेन समाप्तिः भवेत्। यदि भवतः कुत्रचित् संशयः अस्ति, यदि सन्देहः भवति तर्हि भवन्तः अत्र कामेण्ट् बाक्स् मध्ये निश्चयेन पृच्छन्तु। यदि कक्षादिकं सूचना अपि न प्राप्नुवन्ति तदपि अत्र सूचयन्तु। तस्य समाधानं वयं शीघ्रातिशीघ्रं कुर्मः एव। विरमामि मित्राणि, अग्रे पुनश्च मिलामः। तावत्पर्यन्तं जयतु